अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमते निगमान्तमहादेशिकाय नमः। पादुका सहस्रे द्वादश 12 ಪುಷ್ಪ ಪದ್ಧತಿ. ಇದೊಂದು 10 ಪಾಶುರಗಳನ್ನ 2 ಸಲ ಆಗಿದೆ. ಸೊ ಎಲ್ಲರೂ ಒಟ್ಟಿಗೆ ಸೇರಿ ಹೇಳುವಂತದ್ದು. ಆಮೇಲೆ ಮುಂದಕ್ಕೆ ಹೋಗೋಣ. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಅಥ 12 ಪುಷ್ಪ ಪದ್ಧತಿ. ಶೌರೇ ಸಂಚಾರ ಕಾಲೇಶು ಪುಷ್ಪವೃಷ್ಟಿರ್ದಿವಶ್ಚ್ಯುತ ಪರ್ಯವಸ್ಯತಿ ಯತ್ರೈವ ಪ್ರಪದ್ಯೇತಾಂ ಪದಾವನೀಂ. दैवतं मम जगत्त्रयार्चिता दिव्यदम्पतिविहारपादुका पाणिपादकमलार्पणात्तयोः या भजत्यनुदिनं सभाजनम्। तव रङ्गराजमणिपादुनतो पीतार्हणः सुरः सरित्पयस अवतंस चन्द्रकलया गिरिशो नवकेतकीदळमिवार्पयति। कुसुमेषु समर्पितेषु भक्तैः त्वयि पदावनि प्रतिभा षटकोपमुनेस्त्वदेकनाम्नः सुभगं यत्सुरभित्वमस्य नित्यम्। पदे परस्मिन् भुवने विधातुः पुण्यैः प्रसूनैः पुलिने सर्व्याः मध्ये च पादावनि सख्य सिन्धोः आसीच्चतुस्थानमिवार्चनं ते। तवैव रङ्गेश्वर पादरक्षे सौभाग्यमव्याहतमाप्तुकामाः। सुरद्रुमाणां प्रसवः सुजातैः अभ्यर्चयन्त्यप्सरसो मुहुस्त्वां निवेशितां रङ्गपतेः पदाब्जे मन्ये सपर्यां मणिपादरक्षे। तदर्पणादापतिताम् अपश्यत् गाण्डीवधन्वा गिरिशोत्तमाङ्गे पत्राणि रङ्गनृपतेर्मणिपादरक्षे द्वित्राण्यपि त्वयि समर्प्य विभूतिकामाः पर्यायलब्धपुरुहूतपदाशुचीनाम् पत्राङ्कुराणि विलिखन्ति पयोधरेषु निर्वर्तयन्ति तव ये निचितानि पुष्पैः वैहारिकान्युपवनानि वसुन्धरायाम्। कालेन ते कमललोचनपादरक्षे क्रीडन्ति नन्दनवने कृतिनः पुमांसः। अर्चन्ति ये मधुविदो मणिपादरक्षे भावात्मकैरपि परं भवतीं प्रसूनैः। मन्दारधामसुभगैर्मकुटैरजस्रम् वृन्दारकाः सुरभयन्ति पदं तदीयम्। 330 ಶ್ಲೋಕ ಆಯ್ತು. ಮುಂದಕ್ಕೆ 331ನೇ ಶ್ಲೋಕ. ಎರಡೆರಡು ಲೈನ್ ಅನ್ನು ಹೇಳುವಂತ, ಅದನ್ನು ರಿಪೀಟ್ ಮಾಡ್ಬೇಕು. अस्पृष्टदोष परिमर्शम् हस्तापचेयमखिलम् पुरुषार्थवर्गम्। अस्पृष्टदोष परिमर्शम् अलङ्घ्यमन्यैः हस्तापचेयमखिलम् पुरुषार्थवर्गम्. ಯಾರು ಇಟ್ಟು ಹೇಳಾಗುತ್ತೆ ಲಲಿತು ಹೇಳು. ಲಲಿತಾ. अस्पृष्टदोष परिमर्शम् अलङ्घ्यलब्धमन्यैः हस्तापचेयमखिलम् पुरुषार्थवर्गम्. चित्रं जनार्दनपदावनि साधकानां त्वय्यर्पिताः सुमनसः सहसा फलन्ति। चित्रं जनार्दनपदावनि साधकानां त्वय्यर्पिताः सुमनसः सहसा फलन्ति। चित्रं जनार्दनपदावनि साधकानां
त्वय्यर्पिताः सुमनसः सहसा फलन्ति वन्दारुभिः सुरगणैस्त्वयि सम्प्रयुक्ता माला विभाति मधुसूदनपादरक्षी वन्दारुभिः सुरगणैस्त्वयि सम्प्रयुक्ता माला विभाति मधुसूदनपादरक्षे मन्दारुभिः सुरगणैस्तैः सम्प्रयुक्ता माला विभाति मधुसूदनपादरक्षे विक्रान्त विष्णुपद संशयबद्ध सख्या भागीरथीव परिरम्भण काङ्क्षिणी ते विक्रान्त विष्णुपद संशयबद्ध सख्य भागीरथीव परिरम्भण काङ्क्षिणी ते विक्रान्त विष्णुपद संशयबद्ध सख्या भागीरथी परिरम्भण काङ्क्षिणी ते ये नाम रङ्गनृपतेर्मणिपादुके त्वाम् अभ्यर्चयन्ति कमलैरधिकर्तुकामाः ये नाम रङ्गनृपतेर्मणिपादुके त्वाम् अभ्यर्चयन्ति कमलैरधिकर्तुकामाः ये नाम रङ्गनृपते मणिपादुके त्वाम् अभ्यर्चयन्ति कमलैरधिकर्तुकामः कामाः दीर्घ आरोप्य यत्यवहिता नियतिक्रमात् तान् कल्पान्तरीयकमलासनपत्रिकासु आरोपयत्यवहितानि अधिक्रमात्तान् कल्पान्तरीयकमलासनपत्रिकासु आरोप्य यत्यवहितानि अतिक्रमात्तान् कल्पान्तरीयकमलासनपत्रिकासु त्वय्यर्पितानि मनुजैर्मणिपादरक्षे दुर्वाङ्कुराणि सुलभान्यथवा तुलस्यः त्वय्यर्पितानि मनुजैर्मणिपादरक्ष्ये दूर्वाङ्कुराणि सुलभान्यथवा तुलस्यः त्वय्यर्पितानि मनुजैर्मणिपादरक्षे दूर्वाङ्कुराणि सुलभान्यतवा सुलस्यः तुलस्यः साराधिकाः सपदि रङ्गनरेन्द्रशक्त्या संसारनागदमनौषधयो भवन्ति साराधिकाः सपदि रङ्गनरेन्द्रशक्त्या संसारनागदमनौषधयो भवन्ति साराधिकास्तपदि रङ्गनरेन्द्रशक्त्या संसारनागदमनौषधयो भवन्ति आराध्य नूनमस्वरार्धनपादुके त्वाम् आमुष्मिकाय विभवाय सहस्रपत्रैः आराध्य नूनमसुदार्दनपादुके त्वाम् आमुष्मिकाय विभवाय सहस्रपत्रैः आराध्य नूनमसुरार्दनपादुके त्वाम् आमुष्टिकाय विभवाय सहस्रपत्रैः आमुष्मिकाय मन्वन्तरेषु परिवर्तिषु देवि मर्त्याः पर्यायतः परिणमन्ति सहस्रनेत्राः मन्वन्तरेषु परिवर्तिषु देवि मर्त्याः पर्यायतः परिणमन्ति सहस्रनेत्राः मन्वन्तरेषु परिवर्तिषु देवि मर्त्याः पर्यायतः परिणमन्ति सहस्रनेत्राः धन्यैस्त्वयिति दशरक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि धन्यैस्त्वयि त्रिदशरक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि धन्यैस्त्वयि रक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि विश्रंसिना विनमतो गिरिशोत्तमङ्गात् आरग्वधेन मिलितान्यपृथग्भवन्ति विस्रंसिना विनमतो गिरिशोत्तमाङ्गात् आरघ्वधेन मिलितान्यपृथग्भवन्ति विश्रंसिना विनिमतो गिरिशोत्तमाङ्गात् आरग्गदेन मिलितान्य पृथग्भवन्ति
विश्वोपसर्गशयनं त्वयि मन्यमानैः वैमानिकैः प्रणहितं मणिपादरक्षी विश्वोपसर्गशमनं त्वयि मन्यमानैः वैमानिकैः प्रणहितं मणिपादरक्षे विश्वोपसर्गशमनं तयि मन्यमानैः वैमानिकैः प्रणहितं मणिपादरक्षे पद्मासहाय पदपद्मनखार्चिषस्ते पुष्पोपहारविभवं पुनरुक्तयन्ती पद्मासहाय पदपद्मनखार्चिषस्ते पुष्पोपहारविभवं पुनरुक्तयन्ती पद्मासहाय पदपद्मनकार्चितशिशस्ते पुष्पोपहारविभवं पुनरुक्तयन्ति नाकौकसां शमयितुं परिपन्थिवर्गान् नाथे पदं त्वयि निवेशयितुं प्रवृत्ते नाकौकसां शमयितुं परिपन्ति वर्गान् नाथे पदं त्वयि निवेशयितुं प्रवृत्ते नाकौकसां शमयितुं परिपन्तवर्गान् नाथे पदं त्वयि निवेशयितुं प्रवत्ते त्वत्संश्रितां विजहतस्तुलसीं वमन्ति प्रस्थानकाहळरवान् प्रथमद्विरेफाः त्वत्संश्रितां विजहतस्तुलसीं वमन्ति प्रस्थानकाहळरवान् प्रथमद्विरेफाः तत्संश्रिता विजहतस्तुलसीवमन्ति प्रस्थानकाहळरवान् प्रथमं द्विरेगाः द्विरेफाः विरेप प्रस्थानकाहळरवान् प्रथमं विरेपाः रङ्गेशपादपरिभोगसुजातगन्धाः सम्प्राप्य देवी भवतीं सह दिव्यपुष्पैः रङ्गेशपादपरिभोगसुजातगन्धां सम्प्राप्य देवि भवतीं सह दिव्यपुष्पैः रङ्गेशपादपरिभोगसुजातगन्धां सम्प्राप्य देवि भवतीं सह दिव्यपुष्पैः नित्योपदर्शितरसं न किलाद्रियन्ते नाभि सरोजमपि नन्दनचञ्चरीकाः नित्योपदर्शितरसं न किलाद्रियन्ते नाभि सरोजमपि नन्दन चञ्चरीकाः नित्योपदर्शितरसं न किलाद्रियन्ते नाभि सरोजमपि नन्दनचञ्चरीकाः प्रागेव काञ्चनपदावनि पुष्पवर्षात् संवर्तिते शमितदैत्यभयैः सुरेन्द्रैः रागेव काञ्चन पदावनि पुष्पवर्षात् संवर्तिते शमितदैत्यभयैः सुरेन्द्रैः रागेव काञ्चन पदावनि पुष्पवर्षात् सम्वर्तिते शमतिदैत्यभयैः सुरेन्द्रैः पद्मे क्षणस्य पदपद्मनिमेषलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वम् पद्मे क्षणस्य पदपद्मनिवेशलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वम् पद्मे क्षणस्य पदपद्मनिवेशलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वम् दिशि दिशि मुनिपत्न्यो दण्डकारण्यभागे न जहति बहुमानान्नूनमद्यापि मूलम् दिशि दिशि मुनिपत्न्यो दण्डकारण्यभागे न जहति बहुमानान्यूनमद्यापि मूलम् दिशि दिशि मुनिपत्नो दण्डकारण्यभागे न जहति बहुमानान्नूनमद्यापि मूलम् रघुपतिपदरक्षे त्वत्परिष्कारहेतोः अपचितकुसुमानाम् आश्रमानोकहानाम् रघुपतिपदरक्षे त्वत्परिष्कारहेतोः
अपचितकुसुमानाम् आश्रमानोकहानाम् रघुपति पदरक्षे तत्परिष्कार हेतो अपचित कुसुमानाम् आश्रमानोकहानाम् घटयसि परिपूर्णान् कृष्णमेघप्रचारे पृथिवीरुपहृतैस्त्वं केतकी गर्भपत्रैः घटयसि परिपूर्णान् कृष्णमेघप्रचारे कृतिभिरुपहृतैस्त्वं केतकी गर्भपत्रैः घटयसि परिपूर्णान् कृष्णमेघप्रचारे ऋतुभिर्वहतस्त्वं केतकी गर्भपत्यै पत्रैः गर्भपत्रैः पत्रैः परिणामात् वामतः श्यामलानां प्रणति समयलग्नान् पादुके मौलिचन्द्रान् वरतनुपरिणामात् वामतः श्यामलानाम् प्रणतिसमयलग्नान् पादुके मौलिचन्द्रान् परतनुपरिणामात् वामतश्यामलानां प्रणतिसमयलग्नान् पादुके मौलिचन्द्रान् परिचरणनियुक्तैः पादुके रङ्गभर्तुः पवनतनयमुख्यैरर्पितां त्वत्समीपे परिचरणनियुक्तैः पादुके रङ्गभर्तुः मुख्यैरर्पितां त्वत्समीशे मीपे परिचरणनियुक्ते पादुके रङ्गभर्तुः पवनतनयमुख्यैरर्पितां तत्समीपे विनतविधिमुखेभ्यो निर्विशेषां द्विरेफाः कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिम् विनितविधिमुखेभ्यो निर्विशेषां द्विरेफाः कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिम् विनितविधमुखेभ्यः निर्विशेषाद्विरेगाः कथमपि विभजन्ते काञ्चनी पद्म द्विरेफाः विनतमुदिमुखेभ्यः निर्विशेषाद्विरेगाः कथमपि घागान नहीं ले काका घान है पापा पापा महाप्राण करेक्ट विनीतमुदिमुखेभ्यो निर्विशेषाद्विरेपाः कथमपि विभजन्ते काञ्चनी पद्मपङ्क्ति विधि शिव पुरुहूत स्पर्शितैर्दिव्य पुष्पैः त्वयि सह निपतन्तस्तदुद्यान भृङ्गाः विधि शिवपुरोहूतस्पर्शितैर्दिव्यपुष्पैः त्वयि सह निपतन्तस्तदुद्यानभृङ्गाः निपतन्तः निपतन्तस्तत भृङ्गाः पदापि सुधर निपतन्तस्तदुद्यान निपतन्तस्तदुद्यानभृङ्गाः विधिशिवपुरहूतस्पर्शितै दिव्यपुष्पैः त्वयि सह निपतन्तः सत्तदुद्यानभृङ्गाः निपतन्तः तदुद्यानभृङ्गाः मधुरिपुपदरक्षे मञ्जुभिस्वैर्निनादैः अविदितपरमार्थान् नूनमध्यापयन्ति मधुरिपपदरक्षे मञ्जुभिः स्वैर्निनादैः अविदितपरमार्थान् नूनमध्यापयन्ति मधुरिपुपदरक्षे मञ्जुभिः स्वैर्निनादैः अविदितपरमार्थान् न्यूनमध्यापयन्ति प्रशमयति जनानां संज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् प्रशमयति जनानां संज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् प्रशमयति जनानां संज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् अनुदिनमुपयातैरुत्थितं दिव्यपुष्पैः निगमपरिमळन्ते निर्विशन् गन्धवाहः
अनुदिनमुपयातैरुत्थितं दिव्यपुष्पैः निगमपरिमळन्ते निर्विशन् गन्धवाहः अनुदिनमुपयातैरुत्थितं दिव्यपुष्पैः निगमपरिमळन्ते निर्विशन् गन्धवाहः अखिल भुवन रक्षा नाटकां दर्शयिष्यन् अनिमिषतरु पुष्पैरर्चिते रङ्गमध्ये अखिल भुवन रक्षा नाटिकां दर्शयिष्यन् अनिमिषतरु पुष्पै अर्चिते रङ्गमध्ये अखिलभुवन रक्षानाटिकान् दर्शयिष्यन् अनिमितशरतुपुष्पैः अर्चिते रङ्गमध्ये अभिनयमनुरूपं शिक्षयत्यात्मना त्वां प्रथमविहितलास्यः पादुके रङ्गनाथः अभिनयमनुरूपं शिक्षयत्यात्मना त्वां प्रथमविहितलास्य पादुके रङ्गनाथः अभिनयमनूपं शिक्षयत्यात्मना त्वां प्रथमविहितलास्यः पादुके रङ्गनाथः अगलितनिजरागं देवि विष्णोः पदं तत् त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वाम् अगलितनिजरागं देवि विष्णो पदं तत् त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वाम् अगलितनिजरागं देवि विष्णो पदं तत् त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वाम् भवति विबुधमुक्तैः स्पष्टतारानुषङ्गम् परिसरपतितैस्ते पारिजातप्रसूनैः भवति विबुधमुक्तैः स्पष्टतारानुषङ्गम् परिसरपतितैस्ते पारिजातप्रसूनैः भवति विमदमुक्तैः स्पष्टतारानुषङ्गम् परिसरपतितैस्ते पारिजातप्रसूनैः व्यञ्जन्त्येते विभवमनघं रञ्जयन्त्यस्तुतीर्णः प्राध्वं रङ्गक्षितिपदिपदं पादुके धारयन्त्याः व्यञ्जन्त्येते विभवमनघं रञ्जयन्तः श्रुतीर्णः राध्वं रङ्गक्षितिपतिपदं पादुके धारयन्त्याः व्यञ्जन्ते ते विभवमनघं रञ्जयन्तश्रुतीर्णः प्राद्धं रङ्गक्षिपतिपदिपदं पादुके धारयन्त्याः पदविटोगते रङ्गक्षितिपतिपदम् प्राद्धं व्यञ्जन्ते ते विभवमनघं रञ्जयन्तुश्रुतीनः प्राद्धं रङ्गं क्षितिपतिपदं पादुके धारयन्त्याः नादैरन्तर्निहितनिगमैर्नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पैः स्नपितवपुषो देवी सौस्नातिकास्ते नादैरन्तर्निहितनिगमैर्नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पैः स्नपितवपुषो देवि सौस्नातिकास्ते नादैरन्तर्निहितनिगमैर्नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पस्तपितवपुषो देवी सास्वातिकास्ते देवी सौस्नातिकास्ते दिव्यैः पुष्पस्तपितवपुषो देवी सास्नातिकासे स्नातिकास्ते स्नातिकास्ते देवी सास्नातिकास्ते किं पुष्पैः तुलसीदलैरपि कृतं दूर्वापि दूरे स्थिता त्वत्पूजासु मुकुन्दपादकृपया त्वं कामधेनुः सताम् किं पुष्पैः तुलसीदलैरपि कृतं दूर्वापि दूरे दीर्घपिटुमति तुलसीदलै किं पुष्पैः तुलसीदलैरपि कृतं दूर्वापि दूरे स्थिता
त्वत्पूजासु मुकुन्द पातु कृपया त्वं कामधेनुः सताम् किं पुष्पै तुलसीदलैकरपि कृतं दूर्वापि दूरे स्थिता तत्त्वत्पूजासु मुकुन्द पादु कृपया त्वं कामधेनुः सताम् प्रत्यग्राहृतदर्भपल्लवदलग्रासाभिलाषोन्मुखी धेनुस्तिष्ठतु सा वसिष्ठभवनद्वारोपकण्ठस्थले प्रत्यग्राहृतदर्भपल्लवदलग्रासाभिलाषोन्मुखी धेनुस्तिष्ठतु सा वसिष्ठभवन द्वारोपकण्ठस्थले प्रत्यग्राहदर्पपल्लव दलग्रासाभिलोषोन्मुखी धेनुस्तिषतु सा वसिष्ठभवनात्वारोपकण्ठस्थले चूडारग्वदरजसा चूर्णस्नपनं विधायते पूर्वम् रङ्गेशपादुके त्वाम् अभिषिञ्चति मौलिगङ्गया शम्भुः चूडारग्वधरजसा चूर्णस्नपनं विधायते पूर्वम् रङ्गेशपादुके त्वामभिषिञ्चति मौलिगङ्गया शम्भुः चूडारग्वदरजसा चूर्णस्वपनं विनायते पूर्वं चूडारग्वदरजसा पूर्णस्नपनं विधाय चूडारग्नरजसा चूर्णस्तपनं विधायते पूर्वं रङ्गेशपादुके त्वा अभिषिञ्चति मौलिगङ्गया शम्भुः श्रीरङ्गनाथ दिव्यमणि पादुकाभ्यां नमः इति पुष्पपद्धतिः श्रीरङ्गनाथ दिव्यचरणारविन्दो समर्पयामि 13ನೇದು ಪರಾಗ ಪದ್ಧತಿ ಪಾಂತುವಃ ಪದ್ಮನಾಭಸ್ಯ ಪಾದುಕಾ ಕೇಲಿಪಾಂಸವಃ ಅಹಲ್ಯಾದೇಹ ನಿರ್ಮಾಣ ಪರ್ಯಾಯ ಪರಮಾಣವಃ पान्दवः पद्मनाभस्य पादुका केलिपांसवः अहल्यादेहनिर्माण पर्याय परमाणवः पान्तुवः पद्मनाभस्य पादुका केलिपांसवः अहल्यादेहनिर्माण पर्याय परमाणवः तव संचरणाद्रजो विधूतं यदिदं रङ्गनरेन्द्रपादरक्षे तव संचरणाद्रजो विधूतं यदिदं रङ्गनरेन्द्रपादरक्ष्ये तव संचरणाद्रजो विधूतं यदिदं रङ्गनरेन्द्रपादरक्षे अलमेतदनाविलानि कर्तुं कथकक्षोदयिवाशु मानसानि अलमेतदनाविलानि कर्तुं गतकक्षोधयुवाशु मानसानि अलमेतदनाविलानि कर्तुं कथकक्षोद इवाशु मानसानि पुनरुक्तपितामहानुभावाः पुरुषान् केचिदमी पुनन्ति विश्वम् पुनरुक्तमपितामहानुभावाः पुरुषा केचिदमी पुनन्ति विश्वम् पुनरुक्तपितामहानुभावाः पुरुषा केचिदमी पुनन्ति विश्वम् मधुवैरिपदारविन्दबन्धोः अपरागास्तव पादुके परागैः मधुवैरिपदारविन्दबन्धोः अपरागस्तव पादुके परागैः मधुवैरिपदारविन्दबन्धोः अपरागा तव पादुके परागैः अभियक्तजनो निजार्भगाणां बहुशो रङ्गनरेन्द्रपादरक्षे अभियुक्तजनो निजार्भकाणाम् बहुशो रङ्गनरेन्द्रपादरक्षे अभियुक्तजनो निजार्भकाणां बहुशो रङ्गनरेन्द्रपादरक्षे अवलेपपिशाचमोचनार्थं
रजसा लिम्पति तावकेन देहान् अवलेपपिशाचमोचनार्थम् रजसा लिम्पति तावकेन देहान् शिरसा अवले अवलेपपिशाचमोचनार्थं रजसा लिम्पति तावकेन देहान् शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजंसि शिरसा परिगृह्य लोकपालाः तव पादुके रजांसि शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजांसि विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्त्रमाविशन्ति विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्त्रमाविशन्ति विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्त्रमाविशन्ति कृतिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते बुधिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते कृतिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते रजसस्तमसोऽपि दूरभूतं परिपश्यन्ति विशुद्धमेव सत्त्वम् रजसस्तमसोऽपि दूरभूतम् परिपश्यन्ति विशुद्धमेव सत्त्वम् रजसस्तमसोऽपि दूरभूतं परिपश्यन्ति विशुद्धमेव सत्त्वम् अधिकं परमश्चितोऽपि वेदाः प्रयतो रङ्गधुरीणपादरक्षे अधिकं पदमाश्रितोऽपि वेदाः प्रयतो रङ्गधुरीण पादरक्षे अधिकं पदमाश्रितोऽपि वेदाः प्रयतो रङ्गधुरीण पादरक्षे अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव वेवि नाभिजातः अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः शुद्धः सत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ शुद्धसत्त्वौ वपुश्चैव भवत्या पादुके विरजसौ हरिपादौ शुद्धः सत्त्वै पुष्पैव भवत्या पादुके भवत्या शुद्धै वपुषैव भवत्या शुद्धै सत्पुषैव भवत्या पादुके शुद्ध सत्व वपुष एव वपुषैव वपुंद्र शरीर शुद्ध सत्व भवत्या पादुके विरजसौ हरिपादौ अस्तु किं पुनरिदं रजसा ते शुद्ध सत्वमयता मनुजानाम् अस्तु किं पुनरिदं रजसा ते शुद्धसत्त्वमयता मनुजानाम् अस्तु किं पुनरिदं रजसा ते शुद्धः सत्त्वमयता मनुजानाम् तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिनाम् तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिनाम् तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिनाम् प्रस्तरस्य पदवीगतस्य यत् व्याचकारमुनिधर्मधारताम् प्रस्तरस्य पदवीगतस्य यत् व्याचकारमुनिधर्मधारताम्
प्रस्तरस्य पदवीगतस्य यत् याचकार मुनिधर्मधारताम् रङ्गेशयस्व पुरुषस्य जगद्विभूत्यै प्रत्यापरिक्रमविधौ मणिपादरक्षे रङ्गेश यस्य पुरुषस्य जगद्विभूत्यै रथ्या परिक्रमविधौ मणिपादरक्षे रङ्गेशयस्य पुरुषस्य जगद्विभूत्यै रत्या परिक्रमविधौ मणिपादरक्षे सीमन्तदेशमनवद्य सरस्वतीनां सिन्धूरयन्ति भवती चरिताः परागाः सीमन्तदेशमनवध्य सरस्वतीनां सिन्धूरयन्ति भवती चरिताः परागाः सीमन्तदेशमनवद्य सरस्वतीनां सिन्दूरयन्त भवती चरिताः परागः ಪರಾಗಾಹ. ಇಲ್ಲಿಗೆ 360 ಶ್ಲೋಕಗಳಾಯ್ತು. ಮುಂದಿನ ಪಾಠ ಶುರು ಮಾಡೋಣ. ಒಂದೊಂದೇ ಹಾಫ್ ಸೆಂಟೆನ್ಸ್ ಹೇಳ್ತೀನಿ. ಮಾನ್ಯೇನ ರಂಗ ನೃಪತೆ ಮಣಿಪಾದ ರಕ್ಷೆ मान्येन रङ्गनृपथे मणिपादरक्षे मान्येन रङ्गनृपते मणिपादरक्षे ಚೂಡಾಪದಾನಿ ರಜಸಾ ತವ ಭೂಷಯಂತಹ रूढपदानि रजसा तव भूषयन्तः चूडापदानि रजसा तव भूषयन्तः ಕಾಲಕ್ರಮೇಣ ಭಜತಾಂ ಕಮಲಾಸನಸ್ತ್ವಂ कालक्रमेण भजतां कमलासनत्वम् कालक्रमेण भजतां कमलासनत्वम् ನಾಭಿ ಸರೋಜರಜಸಾಂ ನಿವಸಂತಿ ಮಧ್ಯೆ नाभिसरोजरजसां निवसन्ति मध्ये नाभि सरोजरजसां निवसन्ति मध्ये ನಾಭಿ ಸರೋಜರಜಸಾಂ ನಿವಸಂತಿ ಮಾತರ್ಮುಕುಂದ ಚರಣಾವನಿತಾವಕೀನಾಃ मातर्मुकुन्दचरणावनितावकीनाम् मातः मुकुन्दचरणावनितावकीनाः ಚಿಂತಾವಶೀಕರಣಚೂರ್ಣವಿಶೇಷಕಲ್ಪಾಃ चिन्तावशीकरणचूर्णविशेषकल्पाः चिन्तावशीकरणचूर्णविशेषकल्पाः सञ्चारपांसुगणिकाः शिरसा वहन्तः सञ्चारपांसुकणिकाः शिरसा वहन्तः सञ्चारपांसुकणिका शिरसा वहन्तः विश्वं पुनन्ति पदपद्मपरागलेशैः विश्वं पुनन्ति पदपद्मपरागलेशैः विश्वं पुनन्ति पदपद्मपरागलेशैः आयोजितान्यमलधीभिरनन्यलभ्ये आयोजितान्यमलधीभिरनन्यलभ्ये आयोजितान्यमलदीभिरनन्यलभ्ये पादावनिस्तुतिवधू पटवासकृत्ये पादावनिस्तुतिवधूपटवासकृत्ये पादावनिश्रुतिवधू पटवासकृत्ये त्वत्सञ्चरप्रचलितानि रजांसि शौरेः त्वत्सञ्चरप्रचलितानि रजांसि शौरेः सत्सञ्चरप्रचलितानि रजांसि चौरेः प्रख्यापयन्ति पदपद्मपरागशोभाम् प्रख्यापयन्ति पदपद्मपरागशोभाम् प्रख्यापयन्ति पदपद्मपरागशोभाम् मूर्धानमम्बमुरभिन्मणिपादरक्षे मूर्धानमम्भमुरभिन्मणिपादरक्षे मूर्धानमम्बपुरबिण्बणिपादरक्षे येषां कदापि रजसा भवति पुनाति
येषां कदापि रजसा भवति पुनाति येषां कदापि रजसा भवति पुनाति त्वामेव ते सुकृतिनः स्नपयन्ति काले त्वामेव ते सुकृतिनः स्नपयन्ति काले तामेव ते सुकृतिनः स्नपयन्ति काले मन्दारदामरजसा मकुटच्युतेन मन्दारदामरजसा मकुटच्युतेन मन्दारदामरजसा मकुटच्युतेन रथ्याविहाररजसा परिधूसराङ्गीम् रथ्या विहाररजसा परिधूसराङ्गीम् तत्याविहाररजसा परिधूसराङ्गीम् रङ्गेश्वरस्य ललितेषु महोत्सवेषु रङ्गेश्वरस्य ललितेषु महोत्सवेषु रङ्गेश्वरस्य ललितेषु महोत्सवेषु प्रस्फोटयत्यवनतो मणिपादुके त्वाम् प्रस्फोटयत्यवनतो मणिपादुके त्वाम् प्रस्फोटयत्यवनतो मणिपादुके त्वाम् गौरीपति स्वयमिभाजिन पल्लवेन गौरीपतिः स्वयमिभाजिन पल्लवेन गौरीपतिः स्वयमिभाजिन पल्लवेन निदीयसाहं निजपरागनिवेशपूर्वम् नेदीयसां निजपरागनिवेशपूर्वम् नेदीयसां निजपरागनिवेशपूर्वम् स्पृष्ट्वा शिरंसि भवति भवरोगभाजाम् स्पृष्ट्वा शिरांसि भवति भवरोगभाजाम् स्पृष्टा शिरांसि भवति भवरोगभाजाम् गाढं निपीड्य गरुडध्वजपादरक्षे गाढं निपीड्य गरुडध्वजपादरक्षे गाढं निपीड्य गरुडध्वजपादरक्षे मानग्रहं शमयतीव परैरसाध्यम् मानग्रहं शमयतीव परैरसाध्यम् मानग्रहं शमयतीव परैरसाध्यम् आपातपल्लवतनो अकुमारयूनः आपातपल्लवतनो अकुमारयूनः आपातपल्लवतनो अकुमारयूनः पादावनि प्रविशतो यमुनानिकुञ्जान् पादावनि प्रविशतो यमुनानि कुञ्जान् पादावनि प्रविशतो यमुनानि कुञ्जान् आसीदनङ्गसमरात् पुरतः प्रवृत्तः आसीदनङ्घसमरात् पुरतः प्रवृत्तः आसीदनङ्गसमरात् पुरतः प्रवृत्तः सेनापराग इव ते पदवीपरागः सेनापराग इव ते पदवीपरागः सेनापराग इव ते पदवीपरागः गङ्गापगा तटलता गृहमश्रयन्त गङ्गापगा तटलता गृहमाश्रयन्त्याः गङ्गापगा तटलता गृहमाश्रयन्त्याः पादावनि प्रचलितं पदवीरजस्ते पादावनि प्रचलितं पदवीरजस्ते पादावनि प्रचलितं पदवीरजस्ते प्रायेण पावनतमं प्रणतस्य शम्भोः प्रायेण पावनतमं प्रणतस्य शम्भोः प्रायेण पावनतमं प्रणतस्य शम्भोः उद्धूडनं किमपि नूतनमातनोति उद्धूलनं किमपि नूतनमातनोति उद्दोलनं किमपि नूतनमातनोति
अन्ते तदा त्वमविलम्बितमानयन्ति अन्ते तदा त्वमविलम्बितमानयन्ति अन्ते तदा त्वमविलम्बितमानयन्ति रङ्गाद्भुजङ्गशयनं मणिपादरक्षे रङ्गाद्भुजङ्गशयनं मणिपादरक्ष्ये रङ्गात् भुजङ्गशयनं मणिपादरक्षे कामं निवर्तयितुमर्हसि संज्वरं मे कामं निवर्तयितुमर्हसि सञ्ज्वरं मे कामं निवर्तयितुमर्हसि सञ्ज्वरं मे कर्पूरचूर्णपटलैरिव धूलिभिस्ते कर्पूरचूर्णपटलैरिव धूलिभिस्ते कर्पूरचूर्णपटलैरिव धूलिभिस्ते रङ्गेशपादसहधर्मचरित्वदीयान् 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 मौलौ निवेश्य महितान् पदवीपरागान् मौलौ निवेश्य महितान् पदवीपरागान् मौलौ निवेश महितान् पदवीपरागान् सन्तस्त्रिवर्गपदवीमतिलङ्घयन्तः सन्धस्त्रिवर्गपदवीम् अतिलङ्घयन्तः सन्तश्रीवर्गपदवीम् अतिलङ्घयन्तः मौलौ पदं विदधते विबुधेश्वराणाम् मौलौ पदं विदधते विबुधेश्वराणाम् मौलं पदं विदधते विबुधेश्वराणाम् जलदनिस्कुलिरोड श्रीरंगनाथ दिव्यमणि पादुकाभ्यां नमः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। आदिद्वितशिरोभंग पंचानन पराक्रमः श्रीमान् वेंकटनाथार्य स्थिरं विजयतां भुवि। श्रीमते निगमान्त महादेशिकाय नमः। सर्वं श्री वासुदेवार्पणमस्तु।